ॐ गङ्गणपतये नमः श्रीगुरुभ्यो नमः हरिः ॐ नमस्कार को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर् जन्मसंसारबन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् को धर्मस् सर्वधर्माणा भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः ಮಿಯತೇ ಜಂತುರ್ ಜನ್ಮಸೋಸಾರ ಬಂಧನಾತ್ ಹೀಗೆ ನಾಲ್ಕಾರು ತೊದಲು ಮಾತುಗಳನ್ನು ಆಡಿದ್ದೇನೆ ಇದರಲ್ಲಿ ಏನಾದರೂ ತಪ್ಪುಗಳು ಇದ್ದರೆ ಆ ತಪ್ಪುಗಳನ್ನು ಬಿಟ್ಟು ಒಳ್ಳೆಯದು ಅಂತ ಏನಾದರೂ ಇದ್ದರೆ ಆ ಒಳ್ಳೆಯದನ್ನು ಮಾತ್ರ ಸ್ವೀಕರಿಸಬೇಕು ಅಂತ ಹೇಳಿ ಪ್ರಾರ್ಥನೆ ಈ ನುಡಿಗಳನ್ನೆಲ್ಲಾ ಆಡಿಸಿದ सर्ववो सापित सर्वं श्रीकृष्णार्पणमस्तु